तत्सर्वं सम्पन्नम् इदानीं कौमुद्यां नेट् वशीकृति इत्यस्यापि अर्थः पृष्टः नेट् वशीकृति वसादो कृति प्रत्यय परतः इदानीं न वसादो इत्युक्ते वर्ष प्रत्याहार वर्षप्रत्याहार वर्णादि प्रत्ययः वर्णः यस्य అయితే ఇప్పుడు అష్టాధ్యాయం वस्तु प्रत्ययः यत्र आदौ वर्तते तादृशप्रत्ययाः कानिचन प्रत्ययाः एव सन्ति केचन प्रत्ययाः एव सन्ति तत्र वकारादौ लकारादौ मकारादौ नकारादौ ते एव सन्ति అంటే సర్వే వస్త్రత్యాహారం इति उक्तः किन्तु तत्र प्रत्याहारे चत्वारः वा चत्वारः वर्णाः वर्षप्रत्याहारे चत्वारः किं अभी इदानीं नेट् वशीकृति इत्यस्य काष्ठा पठ्यते भवतीभिः पठ्यते वस्तुतः इदम् अस्माभिः न दृष्टम् अस्माभिः साक्षात् कौमुदी एवम् उच्यताम् तत्र इदानीम् आगतं एषिता एषितु यथा वस्त्रप्रत्ययः वसादिप्रत्ययः पृच्छ ईश्वरः वरः अत्र नास्ति इदानीम् अत्र न वर्तते यथा यथा व इति वस्त्रप्रत्याहारः वरः दीपिका दीपितुं दीप्तः अत्र वा वरः इत्यत्र वरः इत्यत्र वकारः वरच् प्रत्ययः वा इत्युक्ते पुनः अर्थे संशयः जायते वरच् प्रत्ययः दीप्रः अत्र प्रत्ययः घसितः घसितुम् अस्म मकारादिप्रत्ययः याचिता याचितुं याञ्च याच्या यजिधातुः न प्रत्ययः नकारः అది చవకపక్షమాత్రం నకారం नन् प्रत्ययः यच्चु न नवचुत्वं स्तोश्चुनास्तुः इत्यनेन नकारस्य स्थाने ञकारः चवकपक्षवर्णः याच्या तदेव मया इतः पूर्वम् उक्तवान् इमान्येव इति न एवं विधानि इत्यर्थः इमान्येव इत्युच्यते तर्हि अन्येषां ग्रहणं नास्ति इति सन्देहः जायते अतः इमान्येव इति नास्ति एवं विधानि इत्यर्थः एवं विधानि इत्युच्यते तर्हि एतत् सदृशानां वशादिप्रत्ययाहारवर्ण आदिप्रत्ययानाम् अन्येषामपि ग्रहणं भवति अत्र स्पष्टप्रयोजनं दृश्यते अत्र स्पष्टं दृश्यते कारणम् अग्रे उच्यते यतः गुणादिषु प्रश्नः भवतीभिः पूर्वमुत्थितः इति उक्तौ पूर्वमेव समाधानम् उच्यते गुणादिषु केचन प्रत्याहाराः एवं विधाः सन्ति
नाम यत्र वशादिप्रत्याहारः वर्णम इत्येतेभ्यः अन्यवर्णादिप्रत्ययाः अपि सन्ति। इदानीं तेषां साक्षात् अष्टाध्याय्ये पाठाभावात् अष्टाध्याय्यां साक्षात् आग्रहणात् वर्णमादौ अष्टाध्यायी पठितप्रत्ययेषु वर्णमादिप्रत्ययविषये प्रयोजनमस्ति। एतदन्यत्रापि उणादिप्रत्ययेषु प्रयोजनमस्ति। अतः इदं परिगणनं नास्ति, इदम् उदाहरणमात्रमेव इत्युच्यते। एवम् एवं सर्वेषां पठनं खलु। ఒక నిమిషం ఈ ఉణాత్ ప్రత్యయాలు కొన్ని చోట్ల ఏదో కృత్ ప్రత్యయాల కింద అంటారు మరి कृतः एव परन्तु साक्षात् नाम अष्टाध्याय्याम् अपठिताः खलु। अष्टाध्याय्याः अपठिताश्चेदपि बहुलग्रहेणेन गृहीताः। अतः बहुलग्रहेण गृहीताः इति कृत्वा एतादृशानां साक्षात् अष्टाध्यायी पठितप्रत्ययः नास्ति। कृत्वा परम्परा प्रत्ययम् अस्ति, साक्षात् प्रत्ययः नास्ति। तदेव मत्वा अत्र एवम् उक्तम्। डप्रत्ययः कीदृशः? पौराणिकः प्रत्ययः न भवति। अत्र बहुलग्रहणादेव न भवति इति कश्चन विचारः। कुत्र बहुलग्रहणम्? उणादेव बहुलमित्यत्र बहुलग्रहणं न भवति इति काचित् चर्चा अस्ति। एवमेव अन्यत्रापि अस्ति। इदानीं न विभक्तौ तुस्माः इत्यादिषु आदिनिकुडवः शः प्रत्ययस्य इत्यादिषु नाम प्रत्ययस्य इति महतः ग्रहणात् एवं विध प्रत्ययत्वं चुटु इत्यादि सूत्रैः यत् इत्वम् उक्तं तदित्वं सार्वत्रिकं न भवति इति ज्ञापकत्वेन साधितमस्ति। इदमुभयमपि अस्माभिः अष्टाध्यायी उणादिसूत्र अध्ययने लयं दृष्टम्। उभयमपि दृष्टम्। एवञ्च अत्र ड इति प्रत्ययः वश्प्रत्ययः अत्र अतः तत्र उणादयो बहुलम् इति समाधीयते खलु। एवमादौ अपि प्रतिषेधो भवति। अतः तत्र उणादयो बहुलम् इति समाधीयते। इदानीम् एतावत्पर्यन्तं ञमन्ताड्डः इति औणादिकः प्रत्ययः यः उक्तः तादृश डप्रत्यये विषयेपि इन्निषेधः भवति। उदाहरणमात्रम् इत्युक्तत्वात् इदं तस्य समाधानम् उच्यते। इदानीं तत्र डप्रत्ययविषये इडागमो न भवति इत्यर्थः। इदानीम् अत्र नेड्वशीकृति सूत्रेण साधनीयः इति मास्तु। उणादयो बहुलमित्यनेन बाहुलकात् सः अर्थः सेत्स्यति इत्युच्यताम्। उणादयो बहुलमित्यनेन बाहुलकं किञ्चित् कार्यम् अन्यदपि भवति। उक्तानुक्तद् नाम बहुलक्षणमस्ति खलु। बहुलर्थान् दाति इति व्युत्पत्त्या वा अथवा क्वचित् प्रवृत्तिः क्वचित् अप्रवृत्तिः क्वचित् विभाषा क्वचित् अन्यदेव कार्यं प्रवर्तते इत्याशयं स्वीकृत्य तादृशम् अन्यत् कार्यं किमत्र इत्युक्ते इडागम अप्रवृत्तिरूपं कार्यम्। इदम् इडागम अप्रवृत्तिरूपं कार्यं कथं सिद्ध्यति इत्युक्ते उणादयो बहुलमित्यनेन बहुलग्रहणात् सिद्ध्यति इत्युच्यते। नेड्वशीकृति इत्यत्र नाम वशी इत्यत्र वष्पदेन वर्णाः एव गृह्यन्ताम्, अन्ये वर्णाः मास्तु। इदानीम् अत्र डप्रत्ययविषये प्रश्नः अस्ति खलु इत्युक्ते इदं प्रकारान्तरेण वार्यते। किं प्रकारान्तरम् इत्युक्ते उणादयो बहुलमित्यनेन बाहुलकम्। तदर्थमेव डापि वश्वर्णः। इदानीं प्रश्नः कः? इदं परिगणनं वा उदाहरणमात्रं वा इत्युक्ते किमुक्तं? प्रथमं परिगणनम् इत्युच्यते तर्हि डप्रत्यये प्रश्नः। डप्रत्ययप्रश्नो नास्ति, क्लेशः नास्ति, प्रकारान्तरेण साध्यते। किं प्रकारान्तरम् इत्युक्ते बाहुल्यं। तस्य समाधानम् उच्यते।
सम्भव उदाहरणप्रदर्शनम् एतत् सम्भव इदानीं बहुलग्रहणेनापि सिद्ध्यति इति वक्तुं शक्यते परन्तु वश्करपदेन वश्प्रत्याहारेण सर्वेपि स्वस्तुतः अन्तर्भवन्ति इति कृत्वा एतद् अन्तर्भावसम्भवमात्रेणेव इदं तस्य उदाहरणं भवति अतः बहुलग्रहणात् इदं सिद्ध्यति इति कथनस्य अपेक्षा नास्ति इदानीं वश्प्रत्याहारे अयं डकारः अन्तर्भवत्येव डकार अन्तर्भावनाय नूतनयत्नः नापेक्षितः अतः किं వార్తికం చెప్పారు కదా నేర్వాసి కృతి అని అంటారు మళ్ళీ వార్తికం చెప్పారు तदेव वार्तिकप्रत्याख्यानं वार्तिकप्रत्याख्यानं क्रियते वार्तिकमस्ति तर्हि अत्र किं बाहुलपेन सः सिद्ध्यति इति वक्तव्यम् इदानीं तत्र अत्र च उभयगौरवं वा अर्धगौरवं वा षड्गौरवं वा भवति उभयमपि यदि वार्तिकमस्ति वार्तिकेन अयमर्थः सिद्ध्यति अतः डप्रत्ययस्य अत्र ग्रहणं नास्ति इत्युच्यते तर्हि डप्रत्ययस्य इडागमनिषेधः भवति वा इत्युक्ते भवति कथं भवति इत्युक्ते बाहुलकात् भवति वस्तुतः तद् वार्तिकमपि अत्र बहुलग्रहणमासीत् चेत् प्रत्याख्यायते एकवारं भाष्यं दृश्यतां भाष्ये गच्छामः प्रथमम् इदं भवतु वयम् एकस्मिन् क्रमे गच्छामः तर्हि अस्माकं स्पष्टता भवति एतस्मात् भवतु अर्धधातुकस्य बलादेवे इति इदम् अस्ति तस्य यत्र प्रकृतिलक्षणः प्रतिषेधो अस्ति तत्र अनेन प्रतिषेधः क्रियते यत्र प्रकृतिलक्षणः प्रतिषेधो नास्ति तत्र अनेन प्रतिषेधः क्रियते इदानीम् अर्धधातुकस्य बलादेः इति उत्सर्गसूत्रं तस्य निषेधसूत्राणि बहूनि सन्ति निषेधसूत्रेषु क्वचित् प्रत्ययनिमित्तीकृत्य निषेधः क्रियते क्वचित् प्रकृतिनिमित्तीकृत्य निषेधः क्रियते प्रत्ययं निमित्तीकृत्य निषेधः क्रियते तर्हि प्रत्ययलक्षणनिषेधः इत्युच्यते अयं प्रत्ययलक्षणनिषेधः प्रत्ययलोपे प्रत्ययलक्षणमिति प्रत्ययलक्षणनिषेधश्च अन्यः उभयोः सर्वात्मनसाम्यं नास्ति इदानीम् आर्धधातुकस्य इक्वलादेः इत्यनेन इडागमः उच्यते अयम् इडागमः बहुभिः प्रकारैः विहितः तत्र निषेधे क्वचित् प्रत्ययाः निमित्तम् उदाहरणार्थं कृ इति सूत्रमस्ति तत्र लिटि इत्यस्ति लिटि नाम किं लिटं निमित्तीकृत्य इडागमस्य निषेधः क्रियते इदानीं लिटं निमित्तीकृत्य इडागमस्य निषेधः क्रियते इति कृत्वा सः कृ इति इत्यादिसूत्रेण उक्तः निषेधः प्रत्ययलक्षणनिषेधः क्वचित् प्रकृतिमाश्रित्य निषेधः क्रियते नाम प्रत्यये विद्यमाननिमित्तमाश्रित्य निषेधः क्रियते एवं विधः प्रकृतिलक्षणः निषेधः इदानीं प्रकृतिलक्षणनिषेधः प्रत्ययलक्षणनिषेधः उभयमपि नाम इडागमस्य निषेधस्य प्रसिद्धम् उदाहरणम् इदानीम् अत्र प्रत्ययलक्षणप्रतिषेधः नास्ति अत्र इत्युक्ते इडागमस्य प्रत्ययलक्षणनिषेधः अस्मिन् विषये नास्ति तदर्थम् अत्र प्रकृतिलक्षणनिषेधाय इदं सूत्रम् आरभ्यते प्रकृतिनिमित्तीकृत्य अत्र किमस्ति అంటే ఇది దుర్గా భవన్ గారు అంటే ప్రకృతి స్టేట్ అనుకోండి అది ఇడాగమం అలా చేస్తుంది అప్పుడప్పుడు మనం ప్రత్యయాన్ని చూడాలి కదా అంటే वस्तुतः अयं विचारः महान् विचारः इदानीम् अस्माभिः इदं ज्ञातव्यम् इत्युक्ते वस्तुतः कृ इत्यत्र कश्चन क्रादिनियमः उच्यते सः क्रादिनियमः ज्ञातव्यः क्रादिनियमः दृश्यते चेदेव अत्र पुनः अस्माकं स्पष्टता भवति क्रादिनियमस्य अवश्यं पुनः घण्टात्रयम् अपेक्षते क्रादिनियमः
तत्र नास्ति निषेधविषये खलु प्रश्नः అదే కదా విషయం आर्धधातुकसिद्बलादेः इत्यनेन किमुच्यते प्रत्ययस्य इडागमः उच्यते प्रत्ययस्य इडागमः उच्यते तदेव बलादेः आर्धधातुकस्य इडागमो भवति बलादेः आर्धधातुकस्य इडागमो भवति तत्र तेन सूत्रेणेव प्रत्ययस्य इडागमः उच्यते सः प्रत्ययस्य उक्तः इडागमः एव बहुभिः प्रकारैः निषिद्धः एकाच उपदेश अन्तात्तात् एकमस्ति एकाच उपदेश अन्तात्तात् एकं नाम उत्सर्गसूत्रम् उपदेशे यः एकाच अन्तात्तश्च धातुः ततः परं बलाद्यार्धधातुकः भवति तर्हि प्रत्ययः तस्य इडागमो न भवति अयं निषेधः कीदृशः इत्युक्ते प्रकृतिलक्षणनिषेधः परन्तु एतस्य पुनः क्रादिनियमः वर्तते क्रूस्रू इत्यादि सूत्रेण किमुच्यते क्रूस्रू इत्यादिभ्यः धातुभ्यः परस्य बलाद्यार्धधातुकस्य इडागमो न भवति इदानीं तत्र नियमः एकाच उपदेशे अन्तात्तात् इत्यनेन विषयस्य खलु पुनः तत्र क्रूस्रू इति सूत्रं किमर्थम् इत्युक्ते तत्र नियमः कश्चन कल्पितः नाम प्रकृत्याश्रयं वा निमित्तीकृत्य इडागमः यदि भवति तदा क्रादिभ्यः नाम लिटि भवति तर्हि क्रादिभ्यः एव अन्येभ्यः न भवति इति तत्र नाम विकल्पः साधितः भवतु इदानीम् अत्र प्रकृतिलक्षणः प्रतिषेधो नास्ति आत्मनिवेशकं प्रतिषेधः नास्ति तत्र अनेन प्रतिषेधः क्रियते एवम् इदमपि इदानीम् अत्र निमित्तं किं वशी इति वशादिप्रत्ययः अतः प्रत्ययः अत्र निमित्तमस्ति इदानीम् अत्र प्रकृतिमाश्रित्य निषेधं वक्तुं न शक्नुमः अत्र सूत्रे तथा नास्ति खलु सूत्रं किमस्ति प्रकृतिः एवं विधः धातुः भवेत् इति नास्ति किमपि नास्ति कीदृशः अपि धातुः भवतु कीदृशादपि धातोः प्रत्ययः यदि वशादिप्रत्ययः भवति तदा इडागमो न भवति अतः अत्र किं जातम् अत्र नास्ति अत्रैव नास्ति अत्रैव प्रकृतिलक्षणः निषेधः नास्ति प्रकृतिलक्षणः निषेधः अत्र नास्ति कृत्वा अत्र प्रत्ययलक्षणः निषेधः अत्र आरभ्यते आदौ इदमुच्यते तदेव आदावेव अस्ति आदौ इत्युक्ते अत्र प्रकरणस्य आदौ इडागमप्रकरणमिदम् इडागमप्रकरणस्य निषेधः आरब्धः तदग्रे अत्रैव आगच्छति न्यासमूलेऽपि अस्ति तदेव आगच्छति निषेधकान्तस्य प्रयोजनं पुरस्तात् निषेधकान्तस्य प्रयोजनम् इत्युक्ते नेद्वशीकृति इति प्रत्ययं प्रथमम् उक्त्वा तदनन्तरम् आर्धधातुकस्य बलादेः इति उत्सर्गस्य कथनम् इत्यतः पुरस्तात् निषेधकान्तस्य प्रयोजनम् इत्युक्ते एवं नेद्वशीकृति इति प्रथमम् उक्त्वा तदनन्तरम् आर्धधातुकस्य बलादेः इति कथनस्य प्रयोजनं किम् इत्युक्ते क्रादिसूत्रे वक्ष्यति क्रूस्रू इति सूत्रमस्ति तत्र वक्ष्यति किन्तु तथा नास्ति तच्चित् तथा उक्तं तस्य प्रयोजनम् उच्यते इदानीं वित्संज्ञा प्रथमम् उक्ता वा न विभक्तो तुस्मान् इति प्रथमम् उक्तं वा गुणः प्रथमम् उक्तः वा वृत्तिः प्रथमम् उक्ता वा అంటే వాటితో సంబంధం లేదంటున్నాను वस्तुतः कश्चन भ्रमः भवति लोके पूर्वं हि अपवादाः अभिविशन्ते पश्चात् उत्सर्गाः इति कश्चन न्यायः लौकिकः अपि न्यायः तथा नास्ति अष्टाध्याय्यां बहुधा अस्ति
अष्टाध्यायम् एवमेव अस्ति इति राजस्य नास्ति। प्रथमम् उत्सर्गसूत्राणि बहुत्र सन्ति, अपवादाः अन्यत्र सन्ति। क्वचित् अपवादाः प्रथमं सन्ति, अनन्तरम् उत्सर्गाः सन्ति, उभयत्रापि अस्ति। लोकं पश्यामः तर्हि प्रथमम् उत्सर्गः, तदनन्तरम् अपवादः, एवमेव बोधो भवति सर्वेषां। क्वचित् ये किञ्चित् मेधाविनः अथवा किञ्चित् बुद्धिमन्तः, तेषां तावत् उत्सर्गबोधाय अपवादं विना न जायते। इदानीम् अपवादः यदा ज्ञायते, अपवादविनिर्मुक्तस्य उत्सर्गबोधो भवति केषाञ्चन अभिप्रायः। उदाहरणम् अत्रैव इदानीं गुणः अस्ति, वृद्धिरस्ति। गुणः कुत्र भवति इत्युक्ते किमुच्यते, यावत्पर्यन्तं वृद्धिप्रसङ्गः न ज्ञायते तावत्पर्यन्तं गुणः कुत्र भवति इत्यत्र स्पष्टता न भवति। अतः उत्सर्गस्य गुणस्य ज्ञानाय अपवादस्य वृद्धेः ज्ञानम् अत्यन्तम् अपेक्षितं भवति। मेधाविनामिदं सामान्यानां नापेक्षितमेव। सामान्याः तादृशः प्रथमं ते प्रथमम् उत्सर्गं भूत्वा संस्पृष्टाः भूत्वा तदनन्तरम् अपवादे प्रविशन्ति। अपवादज्ञानेन उत्सर्गस्य किञ्चित् अवगमने भेदं कल्पयन्ति। मेधाविनस्तु एवं विधा न भवति। प्रथमम् अपवादः एव तेषां बुद्धौ भासेत, अन्यथा अपवादज्ञानं न भवति, उत्सर्गस्यापि भ्रमः भवति इति तेषां मतं। मेधाविनाम् एव स्वभावः। मेधाविनाम् एवमेव भवति। एवमेव भवति इत्युक्ते यदा वयम् अनुभवे गच्छामः तदा सर्वेषाम् इदम् अनुभवगोचरम्। लक्ष्यते अग्रे आगच्छति। सप्तमे अध्याये द्वितीये पादे तदनन्तरं क्रादनीमः आगच्छति। एकादशोपदेशान्तात् इत्यादिकम् उक्त्वा क्रादनीमः आगच्छति। न आचस्ताश्रद्धर्यन्तो नित्यं हितो भारद्वाजस्य इत्यत्र भारद्वाजनीमः क्रादनीमः इत्यादिकं बहु अस्ति। तदस्माभिः अवश्यं द्रष्टव्यं, दृढेन द्रष्टव्यं। भगवान् तावत्पर्यन्तम् अस्माभिः अनुगृह्णात्वा नाम न ज्ञायते। तत्र उत्तमाः विचाराः भवन्ति। अत्र ग्रन्थे सः विषयः नास्ति इति कृत्वा अग्रे सरामः। अग्रे वक्ष्यते, तदपि अग्रे वक्ष्यते। प्रत्ययान्तरे तु ईशिता इतो भावेन तदभावमेव वाचष्टे। इदानीं प्रश्नः कः, ईशिता इत्यस्ति। ईशिता इत्यत्र किमस्ति, तृच् प्रत्ययः। ईशधातुः तृच् प्रत्ययः। ईशिता तृच् प्रत्ययः, तत्र इडागमः अस्ति, अतः ईशिता इति सम्पन्नम्। यदि इडागमः नास्ति तर्हि तत्र ईशिता इति रूपमेव न सम्बध्यते। अतः तृच् विषये किं जातं, प्रत्ययान्तरे ईशिता इत्यादि प्रत्ययान्तरे इतो भावेन, इतः सत्त्वेन एकाचोपदेशान्तात् इति यः प्रत्ययनिमित्तकः प्रच्छेदः तदभावमेव आचष्टे। नाम यत्र प्रकृतिनिमित्तकः निषेधः नास्ति तत्र इडागमो भवति इति आचष्टे। एवं खलु। इदानीम् एकाचोपदेशान्तात् इत्यनेन किं उच्यते, यत्र धातौ उपदेशे एकात्वं वर्तते, एवमेव यः धातुः उपदेशे अन्तात्तश्च वर्तते, तादृशात् धातोः परस्य बलाद्यार्धधातुः प्रत्ययस्य इडागमो न भवति इत्यर्थम् आचष्टे। इदं सूत्रम्। एतेन किं ज्ञातम्, एवंविध धातुः यः वर्तते तस्मात् धातोः परस्य बलाद्यार्धधातुकस्य इडागमो न भवति, एतद् अन्यस्मात् धातोः परस्य बलाद्यार्धधातुकस्य इडागमः भवति इति आरब्धम् इति ज्ञातम्। एतेन एकाचोपदेशान्तात् इत्यनेन प्रत्ययलक्षणः, क्षम्यतां प्रकृतिलक्षणः प्रच्छेदः उच्यते इति कृत्वा एतद् विलक्षणः सर्वोऽपि धातुः इडागमनिषेधं न प्राप्नोति, इडागममेव प्राप्नोति। अतः इदानीम् अत्र नेद्वशीकृति इत्यत्र प्रकृतिभूतः धातुः एकाचोपदेशान्तात् इति न भवति, तादृशधातोः परस्य बलाद्यार्धधातुकप्रत्ययस्य इडागमः न निषिध्येत। तस्य प्राप्तये इदं सूत्रम् आरभ्यते। स्पष्टं वा?
अत्र किमुच्यते एकाचोपदेशे अन्तात्तात् इति सूत्रेण प्रकृतिलक्षणः निषेधः उच्यते विरागनिषेधः एवं सूत्रकथनेन एवंविधधातुः यत्र नास्ति एतद् विलक्षणधातुः यत्र अस्ति तस्मात् परस्य बलाद्याधिधातुकप्रत्ययस्य इडागमो भवति इत्युच्यते भवति एवञ्च एतेन किं जातम् इत्युक्ते नेर्वशीकृति इति सूत्रं नास्ति तर्हि एतत् एकाचोपदेशे अन्तात्तात् इति सूत्रेण एकाचोपदेशे नाम उपदेशे एकाच्क अन्तातोपदिष्ट अन्यस्मात् धातोः बलाद्यादिधातुकस्य इडागमः भवेत् इति स्थितिः तस्य निषेधः अनेन सूत्रेण उच्यते अतः प्रत्ययलक्षणः अयं निषेधः प्रत्ययलक्षणः अयं निषेधः आरब्धव्यः अभूत् किमर्थम् आरब्धव्यः अभूत् इत्युक्ते एकाचोपदेशे अन्तात्तात् इत्यनेन प्रकृतिलक्षणः निषेधः उच्यते इति कृत्वा प्रकृतिलक्षणेन निषेधेन अन्यत्र इडागमः प्राप्यते तस्याः प्राप्तेः निषेधः अवश्यं कर्तव्यः स च निषेधः अनेन सूत्रेण क्रियते स्पष्टं वा प्राप्तिपूर्वको हि निषेधः इति लौकिकः न्यायः निषेधः एवं प्राप्तिः अत्र अस्ति इति कृत्वा तत्प्राप्तिनिमित्तीकृत्य अत्र निषेधः क्रियते ईश्वरः इति ऐश्वर्ये शेषभासा किमपि सूत्रं एवं वरच् प्रत्ययः ईश्वरः तत्र वरच् प्रत्ययः इदानीं नास्ति शेषभासा इत्यादिना वरच् अत्रापि नेत्रः इत्यादिना भस्म इति भस्मदीप्त्योः इत्यादौ अनेकोऽपि दृश्यते इति मन्ये भस्सु मन्नु भस्मं याच्यायां यः एवं चोदयेत् चोदयेत् इति चोदधातुः उदयेत् इति चेदः न कर्तव्यः एवं चोदयेत् ओके एवं चोदयेत् इति वादावन्तादावति परिगणनं क्रियते तदा श्रमदाने एवन्तादः षण्डः शमः शमेकः शङ्खः शङ्खः इत्यादौ एतत् न प्राप्नोति तं प्रति वेदं परिगणनमिति दर्शयितुमः अथ तत्र इत्यादि अथ तत्र गुणादयोर्बहुळम् इति समाधीयते इति लघु अस्ति समाधीयेत समाधीयते तद् औनादिके दत्तत्वे समाधीयते इति परिगणनपक्षभाविसूत्रं परिष्क्रियते इत्यर्थः परिगणपक्षः स्वीक्रियते चेदपि टप्रत्यये खप्रत्यये च दोषो वारयितुं शक्यते प्रकारान्तरेण बाहुल्येन अत्रापि न परिगणनम् एतदिति सम्बध्यते प्रतिषेधस्य सम्भवः सा क्रियते
यत्र कृतिप्रतिषेधः सम्भवति तस्य प्रदर्शनार्थम् एतदुक्तं भवति यत्र वसादो प्रतिषेधः सम्भवति यत्र वसादौ कृति इत् प्रतिषेधः सम्भवति वसादो कृति इत् प्रतिषेधः सम्भवति तस्य प्रदर्शनार्थं गौरवमानादौ न पुनरेतत् परिगणनं तदग्रे कृति इत्यस्य तत्र कृति इत्यस्य एवञ्च अत्र किमुच्यते परिगणनम् उदाहरणमात्रम् इत्यादिकम् उक्त्वा तत्र अथ गुणादयो बहुलमिति समाधीयते इत्यत्र पुनः विचारः कृतः अथ गुणादयो बहुलमित्यस्त्येव खलु तत्र औणाधिके डप्रत्ययेति समाधीयेत इति परिकरणपक्षभावि चोद्यं परिक्रियते यदि परिकरणपक्षः यदि आश्रीयते तत्रापि अत्र ञमन्ताटः इत्यादिषु सूत्रेषु क्लेशो नास्ति खलु इत्युक्ते तस्य समाधानम् उच्यते सम्भव उदाहरणप्रदर्शनार्थमेतदिति अत्रापि न परिकरणमेतदिति सम्बध्यते अत्रापि न परिकरणमेतत् इदं परिकरणं नास्ति उदाहरणमात्रमेव प्रतिषेधस्य उदाह्रियते प्रतिषेधः अत्र उदाह्रियते प्रतिषेधस्य सम्भवः उदाह्रियते अत्रापि प्रतिषेधे सम्भवः वशादि कृतः इण्णतोति इत्युक्ते डादि खादि प्रत्ययाः अपि वशादेः एव भवन्ति इति कृत्वा अत्र प्रतिषेधस्य सम्भवः अस्त्येव तादृशप्रतिषेधसम्भवस्य अत्र उदाहरणं प्रदर्श्यते यत्र कृतिप्रतिषेधः सम्भवति तस्य प्रदर्शनार्थम् एतदुक्तं भवति यत्र कृतिप्रतिषेधः सम्भवति नाम प्रकृते कृत्प्रत्ययेष्वेव औणादिके सम्भवः अस्ति अतः तस्य प्रतिषेधः उच्यते बाहुलकम् इति आगतिकगत्या उच्यते बाहुलकं यत्र एतदपि नास्ति वष्प्रत्याहारे एतत् प्रकारान्तरेण बलात् स्वीकर्तव्यं भवति इत्युच्यते तर्हि तदा बाहुलकं बलम् इदानीं तथा नास्ति वष्प्रत्याहारे स्वतः एव इमे वर्णाः सम्भवन्ति इति कृत्वा तथैव ग्रहणेन लाघवं भवति आगतिकगत्या बहुलग्रहणस्य बहुलग्रहणपर्यन्तम् अनुधावनस्य अपेक्षा नास्ति మనకి అంత ఖచ్చితమైన ప్రయోజనం లేకపోతే పరిగణన అవసరం లేదు वस्तुतः इदं भाष्यं वयं पश्यामः तर्हि अस्माकम् इतोपि स्पष्टता भवति भाष्ये गच्छामः तस्मात् पूर्वम् अत्र पदं निरीक्षणम् इति एकवारं पश्यामः एतावता इदं सम्पन्नं खलु काष्ठमूलं सम्पन्नं कृति इति किं रुद्धिमा अत्र वस्तु मस्तु प्रत्ययो स्तः कृतो न भवतः तत्र नास्ति एवं पदमञ्जर्यां किमुक्तम् पदमञ्जर्यां कृति इति सप्तमी निर्देशः तदादिविद्यर्थः वयं पुरस्तात्करणस्य प्रयोजनं प्रातिसूत्रे वक्ष्यामः उभयं मेलितम् अत्र प्रथमं किम् అంటే ఇక్కడ షష్ఠి చెప్పుకుంటే ఏన విధిస్తదంతజ్ఞాని అంతఃకరణ ఉండేది तथा न भवति चेत् सप्तम्यां तस्य सम्बन्धः नास्ति भाषी इति सप्तमी अस्ति विशेषविशेषे उभयोः सप्तम्यं तत्त्वात् यस्मिन् सदावचनानि इति सूत्रेण तदा इति अत्र उच्यते तावदेव वशी कृति इति सप्तमी निर्देशः तदादित्यर्थः वशी कृति उभयमपि सप्तम्याम् अस्ति किमर्थमस्ति इत्युक्ते तदादिनियमार्थम् अस्ति इति इदम् अस्माभिः आदौ आशङ्कितम् वशः कृतः इत्युच्यते कृत्प्रत्ययस्य इडागमो न भवति इति वक्तव्यम् इदानीं कृत्प्रत्ययस्य इडागमो न भवति इत्युक्ते तर्हि इत्यपेक्षितं तर्हि कृतः इति षष्ट्यन्तं भवतु कृतः इति षष्ट्यन्तम् अकृत्वा सप्तम्यन्तं कृति इति किमर्थम् उक्तम् इति आशङ्का औत्सर्गिकी आशङ्का इयं सन्देशम् तस्य समाधानम् उच्यते यदि षष्ट्यन्तमेव स्यात् तदा तत्र तदादिविधिः दुर्लभः कृतः इति उच्यते तदेव सत्यम् इदानीं तत्रापि लक्षणादिना पुनः कृतः वशः इत्यादिकं स्वीकृत्य इदानीम् आदेः परस्य इति वा स्वीकृत्य परस्य आदौ परस्य
विहितं कार्यं तदादेरेव भवति इति प्रकारान्तरेण महतः नाम क्लेशस्य सम्भावना किमर्थं सप्तमी उच्यते तर्हि अनायासेन ज्ञायते इत्याशयः। इदानीं षष्ट्यन्तम् अस्ति चेदपि बहूनि यनिर्दिष्टदन्तस्य इत्यपि उत्सर्गसूत्रं तस्य पुनः अपवादः आदेः परस्य इत्यस्ति। इदानीं परस्य आदेः विधीयमानं कार्यमिति कृत्वा आदेरेव भवति अन्त्यस्य न भवति। परन्तु एतत् पुनः विचारक्लेशः व्यर्थः सः क्लेशः मास्तु इति मत्वा सप्तम्यन्तमेव उच्चारितम् अनायासेन बोधो जायते। यस्मिन् सदालङ्कारे परिभाष्या सप्तमी निर्देशः तस्य च वयं पुरस्तात्करणस्य प्रयोजनं प्रादिसूत्रे वक्ष्यामः। इदानीं प्रथमं निषेधकाण्डम् उक्त्वा तदनन्तरं उत्सर्ग नाम विधिकाण्डस्य ग्रहणं किमर्थं सूत्रकारैः कृतम् इति अग्रे क्रादिनिमवेलायां वक्ष्यामः इति न्यासे यदुक्तं तदेव अत्रापि उक्तं परमञ्जर्यां। इत्यादेः उपन्यासः प्रकृत्याश्रयः प्रत्येकं न शिष्यति इति प्रदर्शनार्थः। एवम् उपन्यासः प्रकृत्याश्रयः प्रतिषेधो न सिद्ध्यति इति प्रदर्शनम्। इदानीं काष्ठिकामूलं क्षणमेकं पश्यामः। पूर्वं दृष्टं वा न स्मर्यते। काष्ठिकामूलं किमस्ति? ईशिता ईशितुम् इति एकं तृजन्तम् एकं तुमुन्नन्तं च दत्वा उभयोः अपि इडागम प्राप्तिं प्रदर्श्य तदनन्तरम् ईश्वरः इत्यत्र इडागमनिषेधः प्रदर्शितः। ईशिता ईशितुम् उभयत्रापि नाम तृच् प्रत्ययः वा तुन् प्रत्ययः वा अथवा तुमुन् प्रत्ययः एतान् प्रत्ययान् स्वीकृत्य तत्र इडागमं च कृत्वा रूपाणि दत्तानि। अनन्तरम् ईश्वरः इति ईडभावरूपं दत्तम्। एवं किमर्थं दत्तम् इति प्रश्नः युज्यते सर्वेषां बुद्धौ च भासते। इदानीं तस्य समाधानम् अत्र उच्यते। किमुच्यते? ईशिता इत्यादेः उपन्यासः प्रकृत्याश्रयः प्रतिषेधः न सिद्ध्यति इति प्रदर्शनार्थः। ईशिता ईशितुम् इत्यत्र प्रतिषेधः नास्ति। प्रकृत्याश्रयः प्रतिषेधः नास्ति। प्रकृत्याश्रयः प्रतिषेधः कः इत्युक्ते एकाचोपदेशेन तदेव एकाचोपदेशान्तात्तादित्यनेन यः निषेधः उक्तः सः नास्ति इति कृत्वा इदागमः प्राप्यते एव। सः प्रकृत्याश्रितः निषेधः। यत्र प्रकृत्याश्रयेण प्रतिषेधः वर्तते तत्र इदागमनिषेधस्य प्रसक्तिरेव इदानीं इदागमो न भवति एतत् कुत्र कष्टं जातम् इत्युक्ते एकाच उपदेशं दात्तात् इति सूत्रेण कष्टं जातं। तत् सूत्रं किं कथयति? यत्र उपदेशे एकाच् धातुः अथवा उपदेशे अन्दात्तेच्च धातुः वर्तते तादृशधातोः परस्य वलाद्यार्थस्य इडागमो न भवति इति वदति। नाम तस्य सूत्रस्य सः अर्थः। इदानीम् एवं कथनेन अन्यः अर्थः कः उच्यते? एकः अर्थः स्ववृत्त्या वक्ष्यमाणः ज्ञायमानः अर्थः एवंविधधातोः परस्य प्रत्ययस्य इडागमो न भवति इति। अन्यः नाम पारम्परिकः अर्थः व्यग्यवृत्त्या वा ज्ञायमानः अर्थः कः इत्युक्ते एवम् अन्यस्मात् धातोः इडागमो भवति इति। इदानीम् अत्र एवम् अन्यः धातुः प्रकृते अस्ति इति मन्तव्यम्। नेद्वशकृति इत्यादिषु ईशधातुः कीदृशः अस्ति? नाम उपदेशे नाम ईश ऐश्वर्ये इति धातुः। उपदेशे एकाच नास्ति, एकाच धातवः तत्र पठिताः। नाम इमे एकाचः इति तत्र गणः वर्तते। तत्र गणे ईशधातुः नास्ति। एवम् अन्दात्तेच्च अयं धातुः न भवति इति कृत्वा ईशधातुः कीदृशः सम्पन्नः? तदन्यः सम्पन्नः। उपदेशे एकाच उपदेशे अन्दात्तात् इत्यत्र यः प्रत्ययनिषेधं प्राप्नोति तद्विलक्षणः अयम् ईशधातुः सम्पन्नः। अयं विलक्षणः ईशधातुः सम्पन्नः इति कृत्वा ईशधातुः सर्वदा अपि इडागमं प्राप्नोति। नाम ईशधातोः परः आर्धधातुकप्रत्ययः इडागमं लभते इत्यर्थः अनेन आगतः।
एवञ्च किं जातं यावत्पर्यन्तं नेद्वशीकृति इति सूत्रं नोच्यते तावत्पर्यन्तं ईषधातोः इडागमः सर्वदा अस्ति इत्येव भाति यथा ईशिता ईशितुम् इत्यत्र इडागमः अस्ति तद्वत् ईश्वरः इत्यत्रापि इडागमः भवेत् इति उत्सर्गतः ज्ञानं इदम् औत्सर्गिकं ज्ञानं कथम् उत्पन्नम् इत्युक्ते एकाचोपदेशान्तात् इत्यनेन उत्पन्नम् एकाचोपदेशान्तात् इत्यनेन वाच्यः अर्थः एकः अवाच्यः अर्थः अन्यः इदानीम् अवाच्य अर्थः अत्र अवश्यम् अस्माकं सर्वेषां बुद्धौ भासते इदं सर्वत्रापि अस्ति निषेधः यत्र यत्र अस्ति सर्वत्रापि निषेधस्य एवंविधः स्वभावः भवति अयम् आगच्छतु इत्युक्ते अयम् आगच्छतु इति एकः अर्थः अन्यः गच्छतु इति अपरः अर्थः इदानीम् अन्यः गच्छतु इत्यपरः अर्थः अपि औत्सर्गिकः सर्वेषां बुद्धौ भासते इदानीम् अत्र अन्यः गच्छतु इति बुद्ध्या विचारः प्रवर्तते ईषधातुः एकाचोपदेशान्तात् इत्यनेन इडागमनिषेधं न प्राप्नोति इति कृत्वा ईडागमं च नित्यं प्राप्नोति ईडागमं च नित्यं प्राप्नोति इति कृत्वा यदा ईशिता ईशितुम् इत्यत्र ईडागमः सिद्धः एवमेव ईश्वरः इत्यत्रापि ईडागमः भवेदेव इति स्थितिः एवं स्थितो इदं निषेधसूत्रम् आरभ्यते भाषा इत्यादिना वदन्ति नानि कम्पि इत्यादिना नः अस्मि अन्येष्वपि दृश्यन्ते इति मन्ये औणादिके तु व्युत्पत्तिपक्षाश्रयेण अपि इदानीं पतञ्जल्याम् अन्यः नूतनः विचारः आरभ्यते औणादिके किं भवति व्युत्पत्तिपक्षाश्रयेण पुनः इदं कुत्र अस्ति मम पुस्तके एकं अस्ति औणादिके तु व्युत्पत्ति नास्ति औणादिके तु अव्युत्पत्तिपक्षाश्रयेणापि सिद्धं तत्र क्लेशः जातः अव्युत्पत्तिपक्षः यदा उच्यते तदा डप्रत्ययः खप्रत्ययः इत्येव नास्ति अतः तत्र इडागमप्राप्तिः इडागमनिषेधः इति किमपि नास्ति आदौ अस्माभिः अयं विचारः कृतः आदौ इत्युक्ते उणादिभोगमिति सूत्रस्य आदौ उणादीनि अव्युत्पन्नानि व्युत्पन्नानि इति पक्षद्वयम् इदानीं व्युत्पन्नानि इति पक्षे शास्त्रम् आरभ्यते अव्युत्पन्नानि इत्यपि पक्षः अस्ति सः पक्षः पाणिनेः क्वचित् अभिमतः अथवा सर्वदा अभिमतः इति पुनः पक्षभेदाः सन्ति इदानीम् औणादयः ये शब्दाः ते अव्युत्पन्नाः इत्येव उच्यताम् इदानीं तत्र तु दोषः एव नास्ति स्पष्टं खलु डप्रत्ययः भवति बलाद्यापदातुकः इति कृत्वा आपदातुकस्य विद्बलादेः इत्यनेन इडागमः प्रवर्तेते वा इति प्रश्नः डप्रत्ययः खप्रत्ययः अस्ति खलु एवंविधः प्रत्ययः बलादिः भवति तिंशिभ्यः अन्यश्च भवति इति कृत्वा आगदातुकश्च भवति अतः आगदातुकस्य विद्बलादेः इत्यनेन इडागमः भवेदेव इति प्रश्नः तस्य समाधानं किम् इदानीं नेड्वशीकृति इत्यनेन निषेधः परन्तु वशी इत्यत्र वष्पदेन वरणं आदिप्रत्ययाः एव उच्यन्ते इत्युक्तं परिगणनमिति कृत्वा इत्युक्ते अतः उदाहरणमात्रमिदम् उच्यताम् इत्युक्ते उदाहरणमात्रमिति मास्तु परिगणनमित्येव उच्यताम् परिगणनमित्येव उच्यते तर्हि डप्रत्ययस्य एवं खप्रत्ययस्य इडागमः भवेदेव इत्युक्ते न भवति प्रकारान्तरेण बाध्यते किं तत् प्रकारान्तरम् इत्युक्ते बाहुल्यकम् इदानीं प्रकारान्तरं नास्ति गुणादीनि अव्युत्पन्नानि इति प्रकारान्तरं गुणादीनि अव्युत्पन्नानि इति कृत्वा अत्र किं जातम् अव्युत्पन्नानां विषये अयं प्रत्ययः इयं प्रकृतिः इति भेदः एव नास्ति तदेव उच्यते नास्ति इत्येव उच्यते इदानीं तदेव खलु विचारः नास्ति इत्येव नास्ति इति कृत्वा एव खलु विचारः प्रत्ययः न भवति डः खः वा प्रत्ययो न भवति इति कृत्वा
सः प्रत्यये एव न भवति तस्य कृत्वं वा अर्धधातुकत्वं वा सूत्राम् असम्भवं नाम अतः तन्निमित्तकः इडागमः अपि न भवत्येव अतः अत्र परिगणनमेव स्वीकर्तुं शक्यते उदाहरणपर्यन्तम् एवम् एवं उत्तमम् उत्तमं स्पष्टं सरलतया उक्तम् अस्य सूत्रस्य प्रत्ययाः इत्युक्ते एवं विधानि सर्वाणि सम्भवन्ति इति कृत्वा इदमुक्तम् प्रत्ययः कप्रत्ययः కాకుండా వేరే ఆదిగా ప్రత్యయాలు లేవు कृत्प्रत्ययाः न सन्ति इत्युक्ते अष्टाध्याय्यां पठिताः न सन्ति इति तेषाम् आशयः अत्रैव अस्ति खलु शमे कः पूर्वमेव एवं वश् नास्ति वश् नास्ति इति कृत्वा भवतु एवं परिगणनम् अष्टाध्याय्यां द इति अस्ति अतः उदाहरणम् अस्ति अतः उदाहरणमात्रम् एवम् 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 असति कृद्ग्रहणे ఒకవేళ कृद्ग्रहणं లేకపోతే నేను అతి కృతి అని ఉదాహరణకు సార్వధాతుకే ఇత్యస్య इत्यस्यापि इतः अत्र प्रतिषेधः स्यात् अत्र उत्तमतया उक्तम् अत्र बहु उत्तमतया उक्तम् इदानीम् अत्र कृति इति पदं नास्ति तर्हि इदानीं कुत्र निषेधः इत्युक्ते आर्धधातुकस्य इद्बलादेः इत्यस्य निषेधः न परन्तु नाम रुदादिभ्यः सार्वधातुके इति सूत्रेण इडागमः उच्यते तस्यापि निषेधः स्यात् इति मत्वा एवमुक्तमिति पदं रुदादिभ्यः सार्वधातुके इत्यस्यापि इतः अत्र प्रतिषेधः स्यात् तस्य तु अवशादिरवकाशः रोदिति इदानीं यदि तस्यापि प्रतिषेधः स्यात् तर्हि रुदादिभ्यः सार्वधातुके इति सूत्रमेव व्यर्थम् इत्युक्ते सूत्रं व्यर्थं नास्ति अवशादिरवकाशः यत्र वशादिप्रत्ययः नास्ति तत्र इडागमः सिद्ध्यति तस्य तत्प्रयोजनं रोदिति लटि नाम तिप्रत्ययस्य बलादित्वं नास्ति वशादित्वमपि बलादित्वमस्ति वशादित्वं नास्ति इति कृत्वा अत्र नेड्वशीकृति इत्यनेन निषेधः न भवति रुदादिभ्यः सार्वधातुके इत्यनेन इडागमः सिद्ध्यति स्पष्टं वा अवशादिरवकाशः कुत्र अवकाशः कुत्र प्रयोजनं चित्तरोदिति इत्यत्र लटि यदि कृति इति नास्ति तदा प्रश्नः यदि अस्मिन् सूत्रे कृति इति नास्ति तदा किं स्यात् सूत्रं नेड्वशी इति स्यात् तस्य अर्थः कः इडागमो न भवति नेड्वशी वशी इडागमो न भवति वशी इडागमो न भवति इत्युक्ते किं स्यात् यत्र यत्र प्राप्तिः वर्तते तस्य सर्वस्यापि निषेधः कस्य कस्य प्राप्तिः अस्ति सार्वधातुकस्य नाम रुदादिभ्यः सार्वधातुके इत्येतत् सार्वधातुकस्य प्राप्तिः अस्ति आर्धधातुकस्य इद्बलादेः इत्यनेन आर्धधातुकस्य प्राप्तिः अस्ति इदानीं सार्वधातुकस्यापि इदानीम् अत्र उभयत्र नाम इतः इन्न भवति इत्युक्ते सार्वधातुकस्य आर्धधातुकस्य च उभयस्यापि समानाकारत्वेन निषेधः जातः इदानीं तेन किम् इदानीं समानाकारत्वेन निषेधः भवति तर्हि रुदादिभ्यः सार्वधातुके इति सूत्रमेव व्यर्थम् सूत्रमेव व्यर्थम् प्रयोजनम् एकमस्ति तद् व्यर्थं नास्ति क्वचित् लक्ष्ये प्रयोजनमस्ति यत्र
वशादिप्रत्ययः लटिनमस्ति इति तत्र इडागमः लुदादिप्रसारदातुके इत्यस्य प्रयोजनम्। क्वचित् रुरुति वा रुरुतिमेति लिटि पठ्यते। उभयं तदनुक्तं क्रादिनियमः एव इतः सिद्धत्वात्। क्रादिनियमः विलक्षणः। इदानीं क्रादिनियमः कः? एकाचोपदेशान्तार्थादित्यनेनैव सर्वदा इडागमः निषिद्धः। एवं निषेधे क्रादिनियमः व्यर्थः। क्रुसृभ्रू इति सूत्रेण उक्तः निषेधः व्यर्थः। सः व्यर्थः सन् किं बोधयति इत्युक्ते अस्मिन् सूत्रे पठित अष्टानामेव धातूनाम् इडागमो न भवति इति। अस्मिन् सूत्रे पठित अष्टानामेव इडागम निषेधः। एतद् अष्टभ्यः अन्येषां तावत् निषेधो नास्ति। निषेधो नास्ति इति कृत्वा रुदिवा रुदिमा इति इडागमसिद्धिः क्रादिनीयमेनैव सिद्ध्यति। तत्र वारणाय कृति इत्यस्य अपेक्षा नास्ति। स्पष्टं वा? इदम् अत्र पदमञ्जर्याम् उत्तमतया उच्यते। भवत्येव तत्र दोषः नास्ति। अत्र कृति इति नोक्तं चेदपि रुदिति वा रुदिमा इत्यत्र इडागमनिषेधः न भवति। इडागमः सिद्ध्यति। इडागमः सः अपेक्षितः। क्रादिनीयमेन सिद्ध्यति। तेषां धातूनामेव एवम् अन्येषां विधानम्। एवम् उत्तमं। वस्तुतः इदं मूलं पठित्वा अस्माभिः इदं प्रायः आरम्भेन मया न बुद्धं। मया सामान्यतया अत्रापि इडागमप्राप्तिः स्यात् इति मूलपर्यालोचनेन उक्तं। परन्तु उत्तमं पदमञ्जर्यम् उत्तमरीत्या अग्रिमसूत्रे पदमञ्जर्याम् इतोपि विलक्षणः विचारः अस्ति। अग्रिमसूत्रम् इत्युक्ते कुत्र क्युप्चे इति सूत्रवेलाय क्युप्चे इति तत्र अस्मिन् क्रमे नास्ति तस्मिन् क्रमे क्युप्चे इति सूत्रवेलाय उत्तमः विचारः पदमञ्जरीसम्बद्धः अस्ति। वस्तुतः अद्य सः विचारः द्रष्टव्यः इति मया चिन्तितं। परन्तु इदमपि उत्तममेव। इदमपि वयं दृष्टव्यः। उत्तमं चिन्ता करोतु। उत्तमम्। यदि फाइनल सुनते మీకు అంటే ఇంకా వేరే వాళ్ళకి ప్రశ్న లేకపోతే ప్రశ్న అంటే అది ఎట్లా కదా అంటే మహిళాత్వం విచార అన్నారు కదా కుత్ర न स्फुरितं किमपि बहुलं किं बहुले व्यभिचारः अपि अन्तर्भवति इति मया उक्तं। बहुलं व्यभिचारः साधयितुम् అంటే ఎందుకనే చూసాను కదా అనాదయ భవనం అంటే కొద్ది ప్రవృత్తికి కొద్ది నా ప్రవృత్తికి अन्यदेव कार्यम् इदानीं स्वीकृतं खलु। अन्यत् कार्यम् इडागमनिषेधरूपकार्यम् अत्र स्वीकृतम्। अन्यत् कार्यम् కానీ వ్యభిచారం అంటే ఒక్క దాంట్లో ఖచ్చితంగా ఉండి వేరే వాటిల్లో కూడా ఉండే అవకాశం అక్కడ లేకపోవడం అని ఉండదు. విశాఖాలు కానీ లేకపోవడం కానీ కొంచెం అప్రవృత్తి కానీ ఉండదు. వ్యభిచారం అంటే ఒక దాంట్లో ఖచ్చితంగా ఉంటుంది ప్రవృత్తి, ఇంకొక దాంట్లో కూడా ప్రవృత్తి ఉండొచ్చు. భాషా ప్రవృత్తి అంటే వేరే వాటిల్లో కాబట్టి व्यभिचारः इत्युक्ते किम्? व्यभिचारपदस्य अर्थः कः इत्युक्ते अनपेक्षित नाम अलक्ष्ये लक्षणस्य सत्त्वम् इत्युच्यते। अलक्ष्ये एवं सामान्यकारेण अलक्ष्ये लक्षणस्य सत्त्वं व्यभिचारः। अलक्ष्ये लक्षणस्य सत्त्वं नाम किञ्चित् लक्षणम् इदानीम् अस्माभिः वक्तुम् इष्यते। तत्र किञ्चित् लक्षणम् अस्ति अस्माकम्। अस्माभिः लक्षणमुक्तं तल्लक्षणं लक्ष्ये अलक्ष्ये च भवति तर्हि सः व्यभिचारः। तदेव इदानीं सः व्यभिचारः। बहुलं नाम किं? बहुलमित्यत्र यौगिकेन वा अथवा क्वचित् प्रवृत्तिः इत्यनेन वा किमुच्यते? क्वचित् एतद् असम्बद्धमेव कार्यं भवति इत्युच्यते खलु।
असम्बद्धकार्ये इदं किम् असम्बद्धकार्यमपि असम्बद्धकार्यमेव इति न खलु How it has to work, it will act differently. That is differently కాదు కదా అంటున్నాను కదా. तथा असम्बद्धस्य परिष्कारः किमर्थं कर्तव्यः असम्बद्धः इत्युक्ते सर्वात्मना असम्बद्धः कथं केनचित् प्रकारेण असम्बद्धः इत्येव तदेव इंटरसेक्शन इति मया उक्तं कस्मिंश्चित् अंशे प्रविशति सर्वात्मना प्रविशेति इति राजाज्ञा नास्ति परन्तु कस्मिंश्चित् अंशे प्रवेष्टुम् अर्हति भवतु चिन्तयामः अग्रिमकक्षायां चिन्तयामः అంటే ఖచ్చితంగా ఉంటుంది అని చెప్పిన దగ్గర మీరు బహుళమని ఎలా అంటారు ఒకటి ఉంటుంది కదా ఖచ్చితంగా తర్వాత మీరు అలక్ష్యంలో కూడా बहुले तदपि प्रविशति खलु बहुले तन्नास्ति इति वक्तुं शक्यते वा बहुले तन्नास्ति अपि अस्ति किल बहुले तन्नास्ति इति वक्तुम् अशक्यत्वात् तदपि प्रविशति बहुले तन्नास्ति नान्तर्भवति इति वयं दृढं 100% वदामः तर्हि भवतु तथापि नास्ति बहुले तद् भवितुमर्हति मातं भवतु वयं उदाहरणेषु गच्छेम तावदेव अग्रिम कक्षासु वा एवंविध उदाहरणम् अवश्यं भवति चिन्तयामः व्यभिचारः बहुलमिति पदाभ्यां तु भेदः एव दृश्यते व्यभिचारः विशेषेण अभिचरणं व्यभिचारः विशेषेण अभिचरणं चरवतोऽपि चरः అభిచరణం అంటే దానికి ప్రవృత్తి అప్రవృత్తి వికాస అది అలాంటిదే లేదు అక్కడ అంటే అక్కడ కూడా అని तदेव इदानीं पदेषु सर्वदापि यौगिकत्वम् आधारीकृत्य भेदः अस्ति व्यभिचारः अन्यः बहुलं च अन्यत् तत्र पदं नाम यौगिकम् अर्थं स्वीकुर्मः तर्हि भेदः अवश्यं तत्र स्फुटः परन्तु अर्थे अंशतः उभयोः क्वचिदंश ऐक्यमस्ति इति मया उक्तम् एवं खलु पदे प्रश्नः एव नास्ति व्यभिचारशब्दः अन्यः व्यभिचारपदमन्यत् तस्य अर्थः अन्यः बहुलं च अन्यत् तस्य अर्थश्च अन्यः परन्तु अन्ततो गत्वा उभयोः क्वचिदंशे ऐक्यमस्ति स्त्री नाम क्वचिदंश ऐक्यं पश्येम कस्मिंश्चित् अंशे ऐक्यं कः सः अंशः इत्यादिकं विचारयामः ఇందులో నాలుగోది ఉంది కదా మీరు అది తీసుకోమంటున్నారు కదా అంటే నాకు అర్థమైంది ఏంటంటే ప్రతి అదేగా ఇక్కడ వర్తిస్తుంది అని చెప్తున్నారు మీరు కదా అది నాకు కదా అన్ని ఒకేసారి అప్లై అవ్వాలని లేదు కదా ఏదో ఒకటి అప్లై అవుతుంది ఇందులో నాలుగోది తీసుకోవాలి అన్నారు అంతే కదా వచ్చి ధన్యదేవా ఆ ప్రకారం అని చెప్తున్నారు किञ्चित् युक्तं एवम् एवम् నాలుగోది ఒకటే వస్తుంది నాలుగు అర్థాలు వస్తాయా నాలుగు అర్థాలు ఎందుకు వస్తాయి ఒకటే వస్తుంది तदेव तदेव चतुर्थांशे तत्रापि क्वचिदंशे प्रविशति चतुर्थांशेपि पुनः एकदेशः चतुर्थांशे क्वचित् अन्यत् इत्युक्ते अन्यत् किम् इत्युक्ते अन्यत् सर्वं भवितुमर्हति तत्र अन्यस्मिन् सर्वे क्वचित् कुत्रचित् 1% प्रायः तद्विद्यते तदेव मया उक्तम् आरम्भात् एवमेव उक्तम् यतः बहुलमिति यौगिकः तदा नास्ति खलु व्यभिचारः इत्यस्य यादृशः अर्थः बहुलमित्यस्य यादृशः अर्थः उभयोः कस्मिंश्चित् अंशे अवश्यं तौल्यमस्ति एतत् दर्शनेन ज्ञायते तत् एकरेखांशत्वेन अस्ति वा अथवा रेखा द्वयांशत्वेन अस्ति वा इति अन्यः विचारः व्यभिचार तत्रापि व्यभिचारे बहुलमस्ति लोके व्यभिचारिणी इयमस्ति तत्रापि बहुलार्थः अस्ति एव इदानीं व्यभिचारिणी स्त्री इत्युच्यते व्यभिचरितः पुरुषः पुमान् इत्युच्यते तर्हि तत्रापि इयं स्त्री अनेन पुरुषा युञ्जीता इति लौकिकी स्थितिः
परन्तु यदा काचित् स्त्री तं पुमांसं परित्यज्य अन्यत्र पुंसि गच्छति सा स्त्री व्यभिचारिणी इत्युच्यते तत्रापि अन्यस्य लाभः अस्ति तत्र बहुमर्थं लभते पुमान् भर्ता एक एव न भर्तारं विना अन्यः अपि तत्र लानार्थः अस्ति इति लोकेपि एवमस्ति व्यभिचारः बहुलम् उभयोः लोके अपि कश्चन अर्थः सदृशः अस्ति इत्येव मया उक्तम् एतत् मया कुत्रापि ग्रन्थे न पठितं परन्तु एवं पदार्थदर्शने एवं भासते सर्वात्मना इदं युज्यते वा न इत्युक्ते कालः वदेत् अहं न जानामि अस्तु महोदय एवम् అంటే నాకు అర్థమైంది చెప్పాలి एवम् उत्तमम् उत्तमम् अस्तु महोदय अस्तु ధన్యవాదాలు धन्यवादः రంజిగా దుర్గా భవాని గారి ఆవిడ అప్పుడప్పుడు మాట్లాడతారు ఎక్కువ దిగగా మాట్లాడా అందరూ మాట్లాడతారు ఎక్కువ ఈ మధ్య గ్రామంలో ఎక్కువ మాట్లాడుతున్నాను అమ్మగారు మాట్లాడా సంజయ్ రెడ్డి బాగా కొన్నారు కదా మా ఇంటి పేరు ఏమిట్రా దుర్గమ్మ గారి పేరు దర్భ దర్భ వాళ్ళ మంచి వాళ్ళు అందరూ దర్భ బాబా చేస్తుంది